ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। अतः उच्चारणं कुर्मः एकवारम्। आसीनो दूरं व्रजति आसीनो दूतं व्रजते शयानो याति सर्वतः शयानो याति सर्वतः कस्तं मदामदं देवम् कस्तं मदामदं देवम् मदन्यो ज्ञातुमर्हति। मदन्यो ज्ञातुमर्हति। अशरीरं शरीरेषु अशरीरं शरीरेषु अनवस्थेष्वस्थितम् अनवस्थितं महान्तं विभुमात्मानं महान्तं विभुमात्मानं मत्वा धीरो न शोचति। मत्वा धीरो न शोचति। अयमात्मा प्रवचनेन लभ्यो नायमात्मा प्रवचनेन लभ्यो न बहुना श्रुतेन न मेधया न बहुना श्रुतेन
तमेव वैते यमेव वृणुते तेन लभ्यः तस्यैष तस्यैष आत्मा आत्मा विवृणुते तनं स्वाम् यमे वैश्य वृणुते ते न लभ्यः लभ्यः तस्यैष तस्यैष आत्मा आत्मा विवृणुते तनं स्वाम् विक्षेपः अस्ति। तदेव क्षणं यावत् न श्रूयते स्वामीजी। ज़ूम एरर अस्ति इति भाति। यन्त्रमपि दर्शयति नायमात्मा प्रवचनेन लभ्यः इति। एतदपि न न यन्त्रेण एकं पदमत्र योजनीयं। नायमात्मा प्रवचनेन लभ्यः न मेधया न यन्त्रेण न बहुना श्रुतेन इति करणीयं भवति। अस्तु, अयम् आत्मा प्रवचनेन न लभ्यः अर्थात बहु अधिकं प्रवचनं
वयं कुर्मः अयमात्मा एवमस्ति अयमात्मा एवमस्ति इत्यादि इत्यादि रीत्या। तर्हि बहुप्रवचनस्य अर्थः अस्ति योग्यशास्त्रादिकं विहाय आत्मनः विषये यानि शास्त्राणि वदन्ति तानि शास्त्राणि वयं न जानीमः, वेदान् न जानीमः, तात्पर्यं न जानीमः। अनन्तरं किञ्चित् श्रुत्वा अथवा इतस्ततः किञ्चित् प्राप्य तद्विषये यदा वदामः तदा तेन आत्मबोधः न सम्भवति इत्यर्थः। अयम् आत्मा प्रवचनेन न लभ्यः। कदाचित् धारणाशक्तिः सम्यक् अस्ति, बुद्धिः अस्ति, मेधाशक्तिः अस्ति, यत्किमपि भवतु शीघ्रं स्मरति, कंठस्थीकर्तुमपि तस्य बहु सरलं, कंठस्थीकृतमपि उपस्थितं भवति, वक्तुं शक्नोति यदा कदापि। तादृशी शक्तिः अस्ति चेत्, बुद्धिशक्तिः अस्ति चेत् अपि बहुबुद्धेः विषयः नास्ति आत्मा। यतः बहु तर्कवितर्कद्वारा आत्मा न प्राप्यते, न ज्ञायते। यथार्थतया चिन्तनं तत्र आवश्यकं भवति। अतः न मेधया लभ्यते, न च बहुना श्रुतेन। बहु इतस्ततः गत्वा बहु शृणोति, यथा बहवः सन्ति इदानीं ये भागवत कथाः इत्यादिकं सर्वं कुर्वन्ति। परन्तु कथायां पश्यामः चेत् कथा तु कुत्रचित् अन्वेष्टव्या भवति, अन्यदेव सर्वं भवति। कदाचित् गीतानि भवन्ति, नृत्यानि भवन्ति, भिन्नभिन्नाः कार्यक्रमाः भवन्ति, भिन्नभिन्नं व्याख्यानं भवति, परन्तु वास्तविकतया या कथा अस्ति सा न लभ्यते। एवं श्रवणे अपि तथा अस्ति। बहुविधं वयं शृणुमः, परन्तु आवश्यकं शास्त्रज्ञानं नास्ति, सम्प्रदायद्वारा प्राप्तं नास्ति चेत् तेनपि न लभ्यते। अन्ततो गत्वा एतस्य तात्पर्यमस्ति यत् अस्माकं ये वेदाः शास्त्राणि सन्ति तदनुसारं श्रवणं करोति, विचारं करोति, चिन्तनं करोति चेत् आत्मानं ज्ञातुं शक्यते, प्राप्तुं शक्यते। परन्तु तदपि पर्याप्तं न भवति। यावत् कालपर्यन्तं साधकः स्वयं तदर्थं सन्नद्धः न भवति, सिद्धः न भवति, तदपि न शक्यते। अतः यम् एव एष वृणुते तेन लभ्यः। एषः आत्मा साधकः अहं यावत् कालपर्यन्तं स्वात्मनः वर्णनं न करोमि, आत्मज्ञानं प्राप्तुं, स्वस्य ज्ञानं प्राप्तुं मया स्वस्य वर्णनं करणीयम्, अन्यस्य ज्ञानं प्राप्तुम् अन्यस्य वर्णनं करणीयं भवति। यदि स्वर्गलोकस्य लोकः प्राप्तव्यः अस्ति तर्हि स्वर्गलोकविषये अस्माभिः ज्ञातव्यं, तस्य वर्णनं करणीयं। यदि अहम् आत्मानं ज्ञातुम् इच्छामि तर्हि मम आत्मनः विषये एव चिन्तनीयं भवति, अहं कः इत्यादि रीत्या। अतः यः आत्मनः वर्णनं करोति सः एव आत्मानं प्राप्नोति। अथवा अयम् आत्मा एव प्रभुः अस्ति, ईश्वरः अस्ति। ईश्वरः यदि वर्णनं करोति तदानीं प्राप्यते ईश्वरस्य कृपया प्रसादेन। एवम् अर्थम् अत्र दर्शयति। अर्थात् एवम् एतेन माध्यमेन यदा अहं स्वस्य आत्मनः वर्णनं करोमि तदा अयम् आत्मा मम पुरतः, मम बुद्धेः पुरतः स्वस्वरूपं प्रस्फुटयति, प्रकाशयति। एवं सामान्यः अर्थः अस्ति। भाष्यं पश्यामः, किञ्चित् विवरणं पश्यामः। नायमात्मा प्रवचनेन नायमात्मा प्रवचनेन अनेक वेद स्वीकरणेन वेदस्वीकरणेन लभ्यः ज्ञेयः ज्ञेयः नापि मेधया ग्रन्थार्थधारणशक्त्या न बहुना श्रुतेन केवलेन
न बहुना श्रुतेन केवलेन येन तर्हि लभ्यः इत्युच्यते। केन तर्हि लभ्यते यम् एव स्वात्मानं यम् यम् एव एव स्वात्मानं एषः साधकः वृणुते प्रार्थयते। एषः एषः साधकः साधकः वृणुते प्रार्थयते तेन एव आत्मना वरित्रा तेन एव आत्मना वरित्रा वरित्रा स्वयम् आत्मा लभ्यः ज्ञायते इत्येतत्। स्वयम् आत्मा आत्मा लभ्यः ज्ञायते एवं निष्कामस्य आत्मानमेव प्रार्थयतः एवं एवं निष्कामस्य निष्कामस्य आत्मानमेव आत्मानमेव प्रार्थयतः एव प्रार्थयतः आत्मना एव आत्मा लभ्यः इत्यर्थः। आत्मना एव आत्मा लभ्यः इत्युच्यते। इत्युच्यते तस्य आत्मकामस्य तस्य आत्मकामस्य एष आत्मा विवृणुते प्रकाशयति। एष आत्मा विवृणुते प्रकाशयति पारमार्थिकीं तनुं स्वां स्वकीयाम् स्वयाथात्म्यम् इत्यर्थः। स्वायाथात्म्यम् इत्यर्थः न अयम् आत्मा प्रवचनेन लभ्यः इति। प्रवचनेन अर्थात अनेक वेद स्वीकरणेन, अर्थात सर्वान् वेदान् स्वीकुर्मः। इत्युक्ते यथा व्यवहारे वयं पश्यामः, इदानीं तु कुलनाम्ना अपि तथा परिचीयन्ते। त्रिवेदी, त्रिवेदी, चतुर्वेदी इति नामानि भवन्ति खलु। अर्थात वेदद्वयं तस्य अस्ति, अर्थात वेदद्वयं जानाति अथवा कंठस्थी कृतवान् अस्ति, सः द्विवेदी। एवं यस्य वेदत्रयम् अस्ति, त्रयः अपि वेदाः येन ज्ञाताः इत्युक्ते अत्र वयम् अनन्तरं चिन्तयामः, ज्ञाताः, पठिताः, कंठस्थीकृताः इति सर्वेषु शब्देषु महदन्तरम् अस्ति। केचन चतुरः अपि वेदान् स्वीकृत्य भवन्ति, अर्थात तेषां चतुर्णामपि वेदानां ज्ञानमस्ति अथवा अहं जानामि इति वदन्ति। एवं केचन केवलम् एकमेव वेदं पठन्ति, जानन्ति। अतः एकमेव वेदं पठति, वेदद्वयं वा पठति, वेदत्रयं वा पठति, वेदचतुष्टयं वा पठति, सर्वान् वेदान् वा कंठस्थीकरोति, केवलं पठनेन, केवलं कंठस्थीकरणेन आत्मनः ज्ञानं न संभवति। एकं वेदेषु केवलम् आत्मनः विषये एव वर्णनमस्ति इति नास्ति, अपि तु बहु स्वल्पवर्णनमस्ति, केवलं 4% अस्ति। अन्यथा 80% वेदशास्त्रं तु कर्मकाण्डं सूचयति, 16% वेदशास्त्रम् उपासनां सूचयति, केवलं प्रतिशतचतुष्टयमेव अस्ति यत् वेदान्तं सूचयति। अतः
एतस्मिन् बृहत् वेदसागरे तत् प्रतिशत चतुष्टयम् अन्वेष्टुमपि सामर्थ्यम् आवश्यकम्। एकस्मिन् स्थाने एकस्मिन् प्रकरणे वेदस्य एकं प्रकरणं वेदांत प्रकरणम् उपनिषत् प्रकरणं तथा नास्ति। अर्थात मंत्राः तु यत्र तत्र सन्ति, ततः कः मंत्रः कं विषयं विवृणोति इति सर्वं द्रष्टव्यम्। पुनः अधिकांशतः जनानां प्रवृत्तिः कुत्र भवति? कर्मसु। अतः एतत् कथं प्राप्तव्यं, तत् कथं प्राप्तव्यं, तस्य कृते किं विधानं, के मंत्राः, कथं करणीयम् इत्यादिकं तद्विषये एव पठन्ति, तदेव जानन्ति। अतः अधिकांशतः तु कर्मसु प्रवृत्ताः कर्मज्ञानमेव प्राप्नुवन्ति। एकं तद तेन आत्मज्ञानं तु न सम्भवत्येव इति। द्वितीयं, यदि बहवः वेदाः अपि अधीताः तर्हि अध्ययनं तु कृतम्। अध्ययनमपि त्रिविधमस्ति। केवलम् उच्चारणम् अधीतम्। अतः उच्चारणम् अधीतम् इत्यस्मात् उच्चारणेन केवलेन कः अर्थः इति तु न बुध्यते। अतः उच्यते सर्वान् वेदान् अधीत्य अनन्तरं तेषाम् अर्थः अपि ज्ञातव्यः। तदपि ज्ञातव्यम्। सर्वमन्त्राणाम् अर्थं यदा जानाति तदा तत्र तस्य मीमांसा करणीया, विचारः करणीयः। एतस्मात् कारणात् एव कर्मसु अपि बहुभेदाः सन्ति। तस्मात् वेदव्यास महर्षिणां शिष्यः जैमिनी इति। जैमिनिना आदौ मीमांसा सूत्रं लिखितं, कर्म मीमांसा। अतः वेदानाम् अध्ययनं समाप्य अथातो कर्म मीमांसा इति उच्यते। प्रथमं सूत्रमस्ति। वेदानाम् अध्ययनं यदा समापयति अनन्तरं कर्म मीमांसा करणीया। अर्थात किं कर्म कथं करणीयं, के उपायाः, के मंत्राः, को वा विधिः, एतत् सर्वं ज्ञातव्यम् इति भवति। अर्थात कस्य मंत्रस्य कः उपयोगः, कः मंत्रः विनियोगमन्त्रः अस्ति, कः मंत्रः विधिमन्त्रः अस्ति, एवं तस्य विषये सम्यक् मीमांसा करणीया। अतः मीमांसा शास्त्रमस्ति, मीमांसा सूत्रं जैमिनीय कर्म मीमांसा सूत्रं वेद मीमांसा सूत्रमिति। तदनन्तरम् अत्र केवलं कर्मणां विषये एव मीमांसा अस्ति। अतः कर्म वा उपासना वा, उपासना अपि तदन्तर्गतं भवति, परन्तु कर्मणः विषये एव तत्र मीमांसा अस्ति इति वक्तुं शक्यते। तदनन्तरमेव व्यासमहर्षिणा तत्र ब्रह्ममीमांसा विषये, आत्ममीमांसा विषये, ब्रह्मज्ञान विषये पुनः सूत्राणि लिखितानि। तदेव अस्ति ब्रह्मसूत्रम्। अतः प्रथमं सूत्रमस्ति अथातो ब्रह्म जिज्ञासा। अर्थात वेदाः अधीताः, तद्विषये कर्म मीमांसा अपि कृता, कर्मणः अपि सामर्थ्यं किम् इत्यादिकं सर्वम् अवगतम्। यदि मुक्तिमिच्छति, जन्म मरणात् मुक्तिमिच्छति, जगतः मुक्तिमिच्छति, संसारात् मुक्तिमिच्छति, तर्हि कर्म मीमांसा अनन्तरं कर्माचरण समये एव केचन गुणाः स्वयं संपादिताः भवन्ति। यथा तत्रापि इन्द्रियादीनां नियन्त्रणम् इत्यादिकं स्वाभाविकतया प्राप्यते। पुनः तदनन्तरम् एतत् सर्वं समाप्य साधनचतुष्टयं संगृह्य, साधनचतुष्टयं सम्पाद्य तदनन्तरम् अथ ब्रह्म जिज्ञासा करणीया। अतः प्रथमं सूत्रमस्ति अथातो ब्रह्म जिज्ञासा। एवं केवलं वेदाध्ययनेन
केवलं कंठस्थीकरणेन केवलं कर्मभिः वा कर्ममीमांसया वा आत्मबोधः तु कदापि न संभवति। आत्मबोधः तदा एव संभवति यदा यादृशाः एते केचन आचार्याः ये वेदान् अधीतवन्तः सन्ति, एतत् जानन्ति, ब्रह्ममीमांसामपि आत्मजिज्ञासामपि सम्पाद्य ब्रह्ममीमांसां कृतवन्तः सन्ति, तादृशः श्रोत्रियः ब्रह्मनिष्ठाः ये गुरवः सन्ति, ते यदा एतानि शास्त्राणि पाठयन्ति तदा एव तेषां वेदानां यत् अंतं सारम् अर्थात यत् रसः मूलमस्ति तदस्ति आत्मज्ञानम् उपनिषत् भागः, तस्य बोधः तदा तस्मात् तस्य बोधः भवति। तत्श्रवणेन पुनः श्रवणं कृत्वा मननं करणीयं, निदिध्यासनं करणीयं भवति। अतः श्रवणम् एकं केवलम् अध्ययनं पर्याप्तं नास्ति, श्रवणम् आवश्यकम्। केवलं श्रवणमपि पर्याप्तं नास्ति, योग्यरीत्या श्रवणम् आवश्यकम्, योग्य आचार्य समीपतः श्रवणम् आवश्यकम्। केवलं श्रवणमपि पर्याप्तं नास्ति, संशय निवारणमपि आवश्यकमस्ति। संशय निवारणं निदिध्यासनं तदा संभवति यदा मम स्वस्य तस्मिन् विषये तत्परता अस्ति। अतः मम स्वस्य तत्परता अस्ति इत्युक्ते अहं स्वयम् आत्मानम् अवबोद्धुं तत्परः अस्मि इति मम गाढ़ इच्छा अस्ति, महती इच्छा अस्ति इति अस्ति चेतेव अयम् आत्मा, यदा अहम् आत्मनः विषये विचारं करोमि तदा अयम् आत्मा स्वस्य स्फुरणं करोति। एतदर्थं प्रथमम् अत्र किं लक्षणं दत्तम्, अयम् आत्मा प्रवचनेन अनेक वेद स्वीकरणेन न लभ्यः, तस्मादपि न प्राप्यते इत्युक्ते वेदानाम् अध्ययनं न करणीयम् इति नास्ति, परन्तु अग्रे इतोपि चिन्तनीयम् इति भवति। एवमेव मेधया न अपि मेधया, मेधया अर्थात ग्रंथार्थ धारण शक्त्या, मेधा इत्युक्ते ग्रंथधारण शक्तिः ग्रंथार्थ धारण शक्तिः उभयमपि। ग्रंथधारण शक्ति अर्थात ये वेद पाठिनः सन्ति, समग्रं वेदं वेदस्य समग्रान् मंत्रान् ते धारयन्ति, कंठे धारयन्ति, तेषां ते मंत्राः कंठस्थिताः भवन्ति इति। इतोपि अस्ति बहवः अस्माकं मध्ये भवन्ति येषां व्याकरणसूत्राणि सर्वाणि मुखे सन्ति। भगवद्गीतायाः 700 श्लोकाः मुखे सन्ति, प्रतिश्लोकम् अर्थः अपि अस्ति वा इति द्रष्टव्यम्। अतः यथा श्लोकाः मुखे सन्ति कंठे सन्ति तथैव तेषाम् अर्थानामपि धारणं करणीयम्। अतः ग्रंथधारणं मेधाशक्त्या संभवति, ग्रंथार्थधारणमपि इत्युक्ते तेषां यत् तात्पर्यमस्ति अर्थः अस्ति तदपि धारणं कुर्वन्ति। परन्तु ग्रंथार्थधारण शक्त्या केवलं किं भवितुमर्हति, प्रवचनं कर्तुं शक्नोति, तेषां वाक्यानां कोटेशन् कर्तुं शक्नोति, कोटेट् कृत्वा वाक्यानि किमपि प्रवचनं वक्तुं शक्नोति। भगवद्गीतासु एवम् उक्तमस्ति, वेदेषु एवम् उक्तमस्ति इति प्रवचनं कर्तुं शक्यते। परन्तु अहं ब्रह्मास्मि, तत्त्वमसि इत्यादि महावाक्यानाम् अर्थबोधः अस्ति वा, तदस्ति चेतेव वस्तुतः आत्मनः ज्ञानं संभवति, अन्यथा न संभवति। अतः केवलं मेधाशक्त्या अपि आत्मबोधः न संभवति इत्यर्थः। न च बहुना श्रुतेन किं करोति, बहुश्रवणम् इत्युक्ते बहूनि प्रवचनानि इत्यादीनि पश्यति शृणोति इत्युक्ते सर्वाणि प्रवचनानि अयोग्यानि इति अहं न वदामि। तत्र तेषु प्रवचनेषु भागवत कथासु अपि यदा आत्मनिरूपणम् आगच्छति, परमात्मनिरूपणम् आगच्छति, तद यदा योग्यरीत्या यथार्थरीत्या शृणोति अवधारयति चेत् तेन भी बोधः भवति।
परंतु तत्र रुचिः न भवति चेत् किं भवति? केवलं कथासु रुचिः चेत् आत्मवर्णनम्। अतः बहवः भागवत कथा वक्तारः सन्ति, ते अन्तिमं प्रकरणं त्यजन्ति एव। एकादश अध्यायः अस्ति, तद् एकादशस्कन्धः, तत् त्यजन्ति एव, यतः तस्मिन् स्कन्धे एतत् सर्वमेव अस्ति, आत्मनः बोधः इत्यादिकं सर्वं तत्र अस्ति। अतः ब्रह्म विषये यदस्ति तद् स्वाभाविकतया एवं रुचि उत्पादनं कर्तुं न शक्यते संभाषणे, बोधने, प्रभाषणे। अतः तान् अंशान् ते त्यजन्ति, न चेत् पब्लिक् नागच्छति, जनाः नागच्छन्ति, ते तैः नावबुध्यते इत्यर्थः। एवम् अतः बहुश्रुतेन अपि न लभ्यते, परन्तु न श्रोतव्यम् इति नास्ति, श्रुत्वा सम्यक् तस्य मननम् आवश्यकं भवति इति। अतः मननार्थं, निदिध्यासनार्थं तु तस्मिन् अस्माकं तत्परता अपेक्षते। अतः केन तर्हि लभ्यः इत्युच्यते? सः आत्मा केन लभ्यः? यम् एव। यम् एव इत्युक्ते यम् स्वात्मानं, स्वात्मानमेव इत्युक्ते अस्माकं विषयः अस्ति, वयं चिन्तयामः। वयं किमर्थम् उपनिषद अध्ययनं कुर्मः? आत्मज्ञानार्थम्। आत्मज्ञानार्थम् उपनिषद अध्ययनं कुर्मः चेत् आत्मा इत्युक्ते मम वा भवतः वा? अहं मम आत्मज्ञानार्थं प्रयासं करोमि वा भवतः आत्मज्ञानार्थं प्रयासं करोमि? सः भिन्नः विषयः अस्ति। अहं मम आत्मानम् अवगच्छामि चेत् अहं भवतः आत्मानमपि अवगच्छामि, यतः एकः एव आत्मा सर्वदेहेषु अस्ति। एकः एव परमात्मा सर्वदेहेषु अस्ति, सः तदेव अस्ति, तदेव अहमस्मि। यदा मम बोधः भवति चेत् अहं सर्व उपाधिनां विषये अर्थात सर्वेषां विषये अवगच्छामि। अतः सर्वेषाम् अवगमनमस्ति, सर्वत्र अहमेव अस्मि चेत् देहस्य आचरणम्, आकारः, रचना, अत्र भेदः अस्ति चेदपि आत्मदृष्ट्या भेदः नास्ति, अहमेव अस्मि। अतः न कुत्रापि तिरस्कारः, न कुत्रापि तद्विषये तथा अंतरंगे तत्प्राप्तुं धावनं वा किमपि तद्विषये न तथा बहु उत्साहः, न च तथा अनुत्साहः, यतः आत्मनः स्वरूपबोधः इति। अतः प्रश्नः कः इत्युक्ते सर्वः अपि ये केपि उपनिषदाध्ययनं कुर्वन्ति, महावाक्यविवेचनं कुर्वन्ति, तेषां सर्वेषां तात्पर्यं किमस्ति? ते स्वात्मनः एव अवबोधं कर्तुम् इच्छन्ति, अहं कः इति। अतः यदा अहं स्वस्य बोधं कर्तुम् इच्छामि तदा मम प्रायोरिटी कुत्र भवेत्? मम आत्मनः विषये ज्ञातव्यं चेत् मम आत्मा एव मम लक्ष्यं भवेत्। यदि तदेव लक्ष्यमस्ति चेत् तद्विषये एव अहं पठनम्, अध्ययनं, श्रवणं, विचारः, प्रश्नः, प्रश्नानां निराकरणं सर्वं प्राप्तुं प्रयासं करिष्यामि। अतः यम् इत्युक्ते स्वात्मानमेव। पुनः एतम् आत्मानं स्वात्मानं कः वर्णनं करोति? प्रसादः स्वस्य स्वात्मानं अवगन्तुम् इच्छति, अतः किं करणीयं? विवेकेन वर्णनं करणीयं प्रसादस्य स्वात्मनः। विवेकः स्वस्य आत्मानं स्वात्मानं बोद्धुमिच्छति, अतः किं करणीयम्? अन्यस्य आत्मा द्रष्टव्या? तथा नास्ति। अतः स्वस्य एव इत्युक्ते विवेकः एव विवेकम् अवगन्तुं प्रयासं करिष्यति। प्रसादः एव प्रसादं, यः प्रसादः इति उच्यते यस्य कृते, अर्थात यः आत्मा, तम् अवगन्तुं
प्रसादः प्रयासं करिष्यति। तथैव अहं भवन्तः सर्वेपि। अतः एषः सः एव साधकः। किमर्थं साधकः इति उच्यते? आत्मानं साधयितुम् इच्छति इति सः आत्मसाधकः। स्वर्गं साधयितुम् इच्छति चेत् स्वर्गसाधकः। अतः सर्वः अपि साधकः। साधकः इत्युक्ते साध्य साधन व्यवहार संपन्नः। तस्य किमपि साध्यमस्ति, प्राप्तुमिच्छति, तत् प्राप्तुं तस्य साध्यस्य कृते साधनानि, अतः साध्य साधनम्, तानि साधनानि उपयुज्य सः तत् साधयति। यथा कश्चन मनुष्यः कुत्रचित् नगरं गन्तुमिच्छति, साध्यं नगरमस्ति, अतः सः किंचन साधनं स्वीकृत्य नगरं गमिष्यति। तथैव वयम् अहम् आत्मानं साधयितुम् इच्छामि, अहं साधकः, अतः आत्मानं साधयितुम् अहमपि कानिचन साधनानि, कानि साधनानि? श्रवणं मननं निदिध्यासनम् इत्यादीनि साधनानि स्वीकृत्य आत्मसाधनं करिष्यामि। अतः साधकः इति। अत्र भेदः कः? अन्यत्र अन्यः विषयः गृहीतव्यः भवति। अत्र तु अहमेव विषयः अस्मि तस्य ग्रहणस्य। अतः अयं साधकः स्वात्मानमेव वृणुते। वृणुते इत्युक्ते स्वाभाविकः अर्थः अस्ति वर्णनं करोति, परन्तु वर्णनं करोति इत्युक्ते प्रार्थयते। प्रार्थयते इत्युक्ते प्रकर्षेण अर्थयते इति प्रार्थयते। अर्थः इति विषयः प्रयोजनं ज्ञातुम् इच्छति। इच्छा, इच्छायामस्ति प्रकर्षेण इच्छति, अर्थात आत्मानमेव अत्यंत उत्कंठतया प्राप्तुम् इच्छति इत्यर्थः। एवं अत्यंता उत्कंठा अस्ति चेत्, तत्परता अस्ति चेत् तेन एव आत्मना वरित्रा। आत्मना इत्युक्ते वरित्रा इत्युक्ते साधकेन अहं भवान् भवती इति भवता भवत्या मया तेन वरित्रा भवता भवतः आत्मा, भवत्याः आत्मा, मया मम आत्मा, तेन स्वयं आत्मा लभ्यः भवति। अहम् आत्मज्ञानं प्राप्नोमि इत्यर्थः। लभ्यः इत्युक्ते तादृशं किमपि अस्ति, यथा आपणं गत्वा मिष्टान्नं आनयति। मिष्टान्नम् आनयति चेत् तत्र पात्रापणं गत्वा मिष्टान्नं पृच्छति चेत् लभ्यते? न लभ्यते। मिष्टान्नापणं गत्वा मिष्टान्नम् इच्छति चेत्, पृच्छति चेत् लभ्यते। तथा अयम् आत्मा लभ्यः मिष्टान्नमिव धनं दत्वा अथवा विना मूल्यं वा स्यूते वा हस्ते वा गृहीत्वा बॉक्स मध्ये गृहीत्वा आनयामः इति न तथा। अतः लभ्यः इत्युक्ते ज्ञायते इत्येतत्। अहं कः इति मम स्वात्मनः बोधः भवति। मम स्वात्मनः बोधः भवति इत्युक्ते अयं मूलविषयः अस्ति अवगन्तव्यम्। इत्युक्ते इदानीम् अहं स्वात्मानं यथा अवगच्छामि, देहम् अधिकृत्य, इन्द्रियाणि अधिकृत्य, बुद्धिम् अधिकृत्य, मनः अधिकृत्य, तथा न अहम् इति बोधः भवति। एवं सः एव बोधः, तेन तदर्थमुच्यते लभ्यः इत्युक्ते ज्ञायते। एवं निष्कामस्य इत्युक्ते आत्मनः कामना यदा भवति, आत्मानम् अवगन्तुं यदा इच्छति, तदा अन्याः सर्वाः इच्छाः त्यक्तव्याः। सामान्य व्यवहारे अपि अस्ति। यदि धनं संपादयितुम् इच्छति तर्हि अटनं भ्रमणं सर्वं त्यक्तव्यं भवति वा न? यदि विद्यां संपादयितुम् इच्छति तर्हि प्रातः कालतः सायंकालपर्यन्तं तदर्थं विद्यालयगमनं, पुस्तकालये उपवेशनं, पठनं, चिन्तनं
करणीयं भवति खलु। अतः सामान्यं विषयम् अपि यदा इच्छामः तदा तदर्थमपि अन्यत् सर्वं त्यक्तव्यं भवति। अत्र तु आत्मा अनन्तरम् अन्ये विषयाः, द्वयोः मध्ये महान् भेदः अस्ति। आत्मानम् अवगन्तुम् अन्तर्मुखता आवश्यकी अस्ति, अन्यान् विषयान् अवगन्तुम् बहिर्मुखता आवश्यकी अस्ति। अन्यान् विषयान् प्राप्तुम् इन्द्रियादीनाम् आवश्यकता अस्ति। आत्मानं प्राप्तुम् इन्द्रियादीनाम् आवश्यकता नास्ति। नेत्रयोः निमीलनम् आवश्यकम् अस्ति। आत्मचिन्तनम् अतः प्रत्यक् चिन्तनम् इति उच्यते। प्रत्यगात्म प्राप्तिः प्रत्यक्, प्रत्यक्ष पराक्च, पराक् इत्युक्ते बहिः, प्रत्यक् इत्युक्ते अन्तः। अतः सर्वथा विपरीतम् अस्ति। एवं चेत् यदा आत्मानमिच्छति तदा अन्यान् विषयान् सर्वान् त्यजति। अतः तेषु विषयेषु तस्य कामना न भवति। किमर्थं? केवलम् आत्मकामः एव अस्ति। अतः सः निष्कामः इति उच्यते। इत्युक्ते यदि निष्कामता नास्ति तदा अपि अयमात्मा न लभ्यः इति ज्ञातव्यम्। अतः निष्कामस्य अस्य आत्मानमेव प्राप्यते। आत्मानं प्राप्नोति एव इत्यर्थः। कथं प्राप्नोति? आत्मानमेव। आत्मा किं करोति? अस्य आत्मना एव आत्मा लभ्यः भवति। इत्युक्ते अन्ततो गत्वा अहं स्वस्य स्वरूपबोधं प्राप्नोमि। अतः आत्मना मया साधकेन आत्मानम् अहं स्वात्मानं प्राप्नोमि इत्यर्थः। कथं लभ्यः इति उच्यते? तस्य आप्तकामस्य, तस्य आत्मकामस्य। इत्युक्ते केवलम् आत्मानमेव कामते सः। तस्य आत्मकामस्य एषः आत्मा किं करोति? स्वरूपं प्रकटयति, विवृणोति। विवृणुते इत्युक्ते प्रकाशयति। प्रकाशयति अर्थात पारमार्थिकीं तनुं स्वाम। स्वीय या पारमार्थिकी तनु, तनु इत्युक्ते शरीरं, पारमार्थिकं रूपम् इत्यर्थः। स्वीयं पारमार्थिकं रूपं स्वकीयां प्रकाशयति। इत्युक्ते स्वयाथात्म्यम्। आत्मा यथा अस्ति तथा इति याथात्म्यम्, तस्य भावः। यथात्मा, यथा आत्मा अस्ति यथात्मा, तस्य भावः याथात्म्यम्। अर्थात आत्मा यथा अस्ति इत्युक्ते आत्मा कीदृशः अस्ति तदेव उच्यते। पूर्वश्लोके पश्यतु। अशरीरं शरीरेषु अनवस्थेषु अवस्थितं महान्तं विभुमात्मानम् इत्यादि रीत्या इतोपि अग्रे आत्मनः स्वरूपं स्पष्टीकरिष्यति यमराजः स्वयं बहुविधैः मंत्रैः। इत्युक्ते अयम् आत्मा तदा एव स्वस्य स्वरूपं प्रकटयति इत्यर्थः। अत्र आचार्याः द्विधा अपि वदन्ति। एतस्य अर्थः अपरः अपि एकः अर्थः अस्ति, यमेवैष वृणुते तेन लभ्यः। इत्युक्ते द्विधा अर्थ, द्वितीयः अर्थः भवति। द्वितीयः अर्थः कः इत्युक्ते एष आत्मा, अर्थात सर्व उपाधिषु सर्वेषु देहेषु विद्यमानः अयं परमात्मा। शिष्यरूपेणपि आचार्यरूपेणपि विद्यमानः अयं परमात्मा। अयं परमात्मा यदा वर्णं करोति, अर्थात यथा गुरुः शिष्यस्य वर्णं करोति, ईश्वरः भक्तस्य वर्णं करोति। यदा ईश्वरः
भक्तस्य वर्णनं करोति, भक्तम् अनुगृह्णाति, तदा सः ईश्वरं पश्यति खलु, ईश्वरदर्शनं प्राप्नोति खलु। अतः बहवः भक्ताः ईश्वरदर्शनं कृतवन्तः इति वयं पठामः, इदानीमपि कुर्वन्ति, अग्रे अपि करिष्यन्ति। यतः मम भक्तिः यदि तथा अस्ति, ईश्वरं परमात्मानं विहाय अन्या कापि इच्छा एव नास्ति, तदा परमात्मा निश्चयेन मम अक्षिपुरतः भवति, साक्षात् भवति, दर्शनं ददाति। यादृशं स्वरूपं परमात्मनः अहं कल्पयामि, तादृशरूपेण परमात्मा दर्शनं ददाति। शिवरूपेण वा, देवी रूपेण वा, विष्णुरूपेण वा, परमात्मा हनुमान रूपेण वा, गणेश रूपेण वा, निश्चयेन परमात्मा दर्शनं ददाति। अतः परमात्मा यदा वर्णनं करोति तस्य मम इति, तदा सः स्वस्य स्वरूपं मम पुरतः प्रकटयति, अर्थात ईश्वर साक्षात्कारं कारयति एव इति अपरम् अर्थम् अपि आचार्याः वदन्ति। अर्थद्वयं यम् एव एष वृणुते, अर्थात एषः साधकः यं स्वात्मानम् आत्मानं वृणुते इति एकः अर्थः। द्वितीयः अर्थः अस्ति यम् एषः वृणुते, एषः आत्मा परमात्मा सर्वान्तर्यामी रूपेण विद्यमानः आत्मा, यम् आत्मानं वृणुते अयम् इदानीम् एतं मोचयामि इति, तं सः आत्मज्ञानेन आत्मसाक्षात्कारेण स्वस्वरूप प्रकटनेन मोचयति इत्यर्थः। एवं द्विधा अपि अर्थः क्रियते। तत्र तात्पर्यं किमस्ति? अत्र एकं यदहं सदा सर्वदा वदामि तत् स्मरणीयम्। आत्मबोधः तादृशः विषयः अस्ति, केवलं बाह्यप्रयत्नेन न सम्भवति। बाह्यप्रयत्नः इत्युक्ते गुरूपसदनं, शास्त्राध्ययनं, शास्त्राणि अध्येतुं, शास्त्राणां हार्दम् अवगन्तुम्, अन्यशास्त्राणाम् अध्ययनं, यथा तर्कशास्त्रं, न्यायशास्त्रम् इत्यादि शास्त्राणि सन्ति, तेषाम् अध्ययनं। संस्कृते एव सर्वमस्ति, अतः व्याकरणम् अध्येतुम्, एतत् सर्वं यत्किमपि अस्ति तत् सर्वमपि अध्ययनं बाह्यमस्ति। एकं बाह्य अध्ययनम् अपि यदा कुर्मः तदा तदपि यदि आत्मसात् भवति इत्युक्ते तस्य अधिग्रहणं भवति, तदा तस्य शास्त्रस्य कृपा अस्ति। तस्य शास्त्रस्य कृपा इत्युक्ते गुरोः कृपा अस्ति। यः गुरुः एवं पाठितवान् तस्य कृपा अस्ति। अतः शास्त्रकृपा गुरुकृपा इति वदामः। शास्त्रकृपा तदा एव भवति यदा शास्त्राणि अथवा शास्त्रं सम्यक्तया अहं मम इति अङ्गीकरोमि, मया एतत् प्राप्तव्यम् एव इति करोमि। तादृशी यदि मम इच्छा भवति तदा तत् शास्त्रं प्राप्यते। अतः तदर्थं द्विधा प्रयासः अस्ति। एकं तु शास्त्राध्ययन प्रयासः, द्वितीयं यस्मात् शास्त्रं प्राप्यते तस्य अपि प्रसन्नता आवश्यकी अस्ति। अतः अस्माकम् आचरणं महत्वपूर्णम् अस्ति। तदर्थम् अस्माकम् आचरणं, सेवाभावः, मनसि शुद्धता, वाक्यशुद्धता, तत्परता, एतत् सर्वं यदा आचार्यः पश्यति तदा आचार्यः प्रसन्नः भवति। अहो, अयम् अथवा इयम् अधिकारी वा अधिकारिणी अस्ति, एतस्मै एतस्यैव शास्त्रबोधनं मया कारणीयम्, अहं निश्चयेन कारयिष्यामि। तथा स्नेहेन सह सर्वम् अर्पयति। वयं पश्यामः, द्रोणाचार्यस्य गुरुकुले बहवः आसन्, परन्तु अर्जुनं प्रति कथं तस्य श्रद्धायाः कारणं किं? तत्र तस्य पुत्रः अपि आसीत्। आदौ पुत्रे एव तथा शास्त्र शिक्षणस्य तस्य श्रद्धा आसीत्, अधिकाधिकं पाठयति स्म।
परंतु पुत्रे तावती तत्परता नासीत् यावती तत्परता सेवा लग्नता अर्जुने सः दृष्टवान् अतः अर्जुनं पुत्रस्य अपेक्षयापि अधिकम् इष्टवान् सर्वं सः तस्य पुरतः प्रदत्तवान् एव एवं शास्त्रकृपा इति उच्यते। ईश्वर कृपा अपि आवश्यकी भवति। ईश्वर कृपा अस्ति चेतेव शास्त्रेषु अस्माकं बुद्धि गच्छति यतः ईश्वर अस्माकं तादृश कर्मणां तत्र सदुपयोगं कारयति योजयति अतः तैः पुण्यकर्मभिः एतादृशाः आचार्याः गुरवः लभ्यन्ते। शास्त्रेषु अस्माकं मनः अपि प्रवृत्तिः अपि भवति यतः मनसः अपि सर्वेषामपि नियन्त्रकः तु परमात्मा एव अस्ति अतः परमात्मा मनः अपि प्रेरयति बुद्धिमपि प्रेरयति देहेन्द्रियाणि सर्वाणि तत्र तस्मिन् कार्ये योजयति तेन लभ्यते इत्यर्थः। एवं तात्पर्यमस्ति अर्थात ईश्वर कृपा परंतु ईश्वर कृपा तो लभ्यते एव प्राप्यते एव ईश्वरस्य कृते सर्वेपि समानाः सन्ति। अस्माकं यदि अस्मासु श्रद्धा स्यात् ईश्वरः निश्चयेन अस्ति तस्य कृपा अस्ति एव। एवं ईश्वर कृपा शास्त्र कृपा एतद्द्वयं तु प्राप्तुं शक्यते एतद्द्वयं तु बाह्यमस्ति। परम आत्मकृपा मम तत्परता तत्तु मया एव निर्णयः कर्तव्यः। यदि आत्मकृपा अपि अस्ति तर्हि आत्मा ईश्वरः परमात्मा निश्चयेन प्राप्यते एव इति एतस्य मन्त्रस्य तात्पर्यम् अस्ति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। ಧನ್ಯವಾದಗಳು ಸ್ವಾಮೀಜಿ. ओम ನಮಸ್ಕಾರ. ಶುಭ ದಿನ. ಧನ್ಯವಾದ ಸ್ವಾಮೀಜಿ. ಧನ್ಯವಾದ ಸ್ವಾಮೀಜಿ. ಶುಭ ದಿನ. ಧನ್ಯವಾದ ಸ್ವಾಮೀಜಿ. ಧನ್ಯವಾದ ನಮಸ್ತೆ ಸ್ವಾಮೀಜಿ. ಸ್ವಾಮೀಜಿ, ಧನ್ಯವಾದ. नमस्ते। ನಮೋ ನಮಃ ಸ್ವಾಮೀಜಿ. ಧನ್ಯವಾದ ಸ್ವಾಮೀಜಿ.